श्रीरङ्गनाथपादुकासहस्रं पद्धति 20 इन्द्रनीलपद्धतिः अनुष्टुप् हरिणा हरिनीलैश्च प्रतियत्नवतीं सदा अयत्नलभ्य निर्वाणामाश्रये मणिपादुकाम् वसन्तमालिका हरिरत्नमरीचयस्तवैते नवनीलीरसनिर्विशेषवर्णाः श्रुतिमूर्धनि शौरिपादरक्षे फलितानुद्भव भेषजं भवन्ति अलकैरिव बिम्बितैः श्रुतीनां हरिनीलैः सृजसि त्वमुन्मयूखैः कमलादयितस्य पादरक्षे करुणोदन्वदि शैवलप्ररोहान् अनखैर्हरिनीलपद्धतीनां प्रथमानैर्मणिपादुके मयूखैः अधरीकुरुषे रथाङ्गपाणेरमिता मूर्ध्वमवस्थितस्य कान्तिं चरणावनि भाति सह्यकन्या हरिनीलद्युतिभिस्तवानुविद्धा वसुदेवसुतस्य रङ्गवृत्तेर्यमुनेव स्वयमागता समीपम् अवधीरित देवतान्तराणामनखैस्त्वं मणिपादुके मयूखैः हरिनीलसमुद्भवैर्विदत्से हरिसारूप्यमयत्नतो जनानाम् उपजाति नेत्रेषु पुंसां तव पादरक्षे नीलाश्मभासा निहिताञ्जनेषु श्रिया समं संसृतरङ्गकोशो निधिस्वयं व्यक्तिमुपैति नित्यम् अभङ्गुरामच्युतपादरक्षे मान्यां महानीलरुचिं त्वदीयां निःश्रेयसद्वारकवाडिकायाशङ्गे समुत्पानकुञ्चिकां नः रथोत्थता जीवयत्यमृतवर्षिणी प्रजास्तावकी दनुजवैरिपादुके घोरसंसरणकर्मनाशिनी कालिकेव हरिनीलपद्धतिः द्रुतविलम्बितं शतमखोपलभङ्गमनोहरा विहरसे मुरमर्दनपादुके मणिकिरीटगणेषु दिवौकसां मधुकरीव मनोहरपङ्क्तिषु वसन्ततिलकम् अन्विच्छदां किमपि तत्त्वमनन्यदृश्यं सम्यक् प्रकाशजननी धृतकृष्णरूपा पादावनि स्फुरसि वासवरत्नरम्या मध्ये समाधिनयनस्य कनीनिकेव मादस्सलीलमधिगम्य विहारवेला कान्तिं समुद्वहसि काञ्चनपादुके त्वं लक्ष्मीकटाक्षरुचिरैर्हरिनीलरत्नैर्लावण्य सिन्धुपृषदैरिव रङ्गधाम्नः क्लृप्तावकुण्डनविधिर्मणिपादरक्षे नीलांशुकैर्वलभिदश्मसमुद्भवैस्ते सङ्गच्छदे मुनिजनस्य मदिसमाधौ रात्रौ समस्तजगदां रमणेन लक्ष्म्याः द्रष्टुं कदाचन पदावनि नैव जन्तुशक्नोति शाश्वतनिधिं निहितं गुहायां
कृष्णानुरूप हरिनीलविशेषदृश्या सिद्धाञ्चनं त्वमसि यस्य न देवि दृष्टेः प्रत्येमि रङ्गनृपदेर्मणिपादुके त्वां कृष्णान्तरङ्गरुचिभिर्हरिनीलरत्नैः विश्वापराधसहनाय पदं तदीयं विश्वम्भरां भगवतीं समये भजन्तीं मत्वामशीं परिमितां भवती तदन्यां वैकुण्ठपादरसिके मणिपादुके स्वान् अङ्गे स्वयं किरणलेपिभिरिन्द्रनीलैराशातडेषु ललितान् पदानवर्णान् मालिनी वलमदनमणीनां धामभिस्तावकानां मधुरिपुपदरक्षे वासरैरव्यपेदा अभिसरणपराणां वल्लवीनां तदासीच्छमिद गुरुभयार्तिः शर्वरी काचिदन्या शतमखमणिभङ्गैरुन्मयूखैर्दिशन्ती शरणमुपगतानां रङ्गनाथेन साम्यं प्रथयसि जगदि त्वं पादुके हैदुकानामुपनिषदुपगीतां तत्क्रतुन्यायवार्तां परिचरति विधौ त्वां पादुके रङ्गभर्तुः पदसरसिजभृङ्गैर्भासुरैरिन्द्रनीलैः प्रकटित यमुनौखा भक्तिनम्रस्य शम्भोः परिणमयसि चूडा विष्णुपद्याः प्रयागम् पदकिसलयसङ्गात् पादुके पत्रलश्रीर्नखमणिभिरुदारैर्नित्यनिष्पन्नपुष्पा शतमखमणिनीला शौरि लावण्यसिन्धोर्निबिडदमदमाला कापि वेलावनी त्वं त्वयि विनिहितमेतत्केऽपि पश्यन्ति मन्दाः शतमखमणिजालं शार्ङ्गिणः पादरक्षे वयमिदमिह विद्मः प्राणिनां भावुकानां हृदयगृहगुहाभ्यः पिदमन्धं तमिस्रं मन्दाक्रान्ता क्लृप्तश्यामामणिभिरसिधैः कृष्णपक्षेण जुष्टा श्रेयपुंसां जनयसि गतिं दक्षिणामुद्वहन्ती तेनास्माकं प्रथयसि परं पादुके तत्त्वविद्भिर्मौलौ दृष्टां निगमवचसां मुक्तिकालाव्यवस्थाम् सद्भिर्जुष्टा समुदितविधुर्जैत्रयात्रा विनोदेष्वातन्वाना रजनिमनखामिन्द्रनीलांशुजालैः चित्रं ख्यादा कुमुदवनतः पादुके पुष्यसि त्वं व्याकोचत्वं विबुधवनिता वक्त्रपङ्गेरुहाणां नित्यं लक्ष्मीनयनरुचिभिः शोभिता शक्रनीलैः सालग्रामक्षितिरिव शुभैः शार्ङ्गिणो रूपभेदैः साकेताद्दे समधिकगुणां सम्पदं दर्शयन्ती मुक्तिक्षेत्रं मुनिभिरखिलैः पादुके गीयसे त्वं पादन्यासप्रियसहचरीं पादुके वासगेहा त्वामारुह्य त्रिचतुरपदं निर्गदे रङ्गनाथे अन्तस्निग्धैरसुरमहिला वेणिविक्षेपमित्रैः
श्यामच्छायं भवति भवनं शक्रनीलांशुभिस्ते यादे बाह्याङ्गणमभियदः पादुके रङ्गभर्तुः सञ्जारेषु स्फुरति वितति शक्रनीलप्रभायाः विश्वक्सेनप्रभृतिभिरसौ गृह्यते वेत्रहस्तैर्भ्रूविक्षेपस्तवति विशदां नूनमाह्वानहेतुः अक्ष्णोरञ्जनकल्पनायवनिका लास्यप्रसूतेर्गदेश्चिद्गङ्गायमुना मुकुन्दजलधेर्वेलातमालाटवी कान्दाकुन्दलसन्ततिश्रुतिवधू कस्तूरिकालङ्क्रिया नित्यं रत्नपदावनिस्फुरति ते नीलामणिश्रेणिका पृथ्वी निरन्तरपुरन्तरोपलभुवं द्युतिं तावकीमवैमि मणिपादुके सरणिसङ्गिनीं रङ्गिणः तदीय नवयौवनद्विरदमल्लगण्ठस्थलीगलन् मदच्छलञ्चला बहुल कज्जलश्यामिकां शिखरिणी प्रतीमस्त्वं पादावनि भगवतो रङ्गवसतेर्घनीभूतामिद्धं पदकमलमाध्वीपरिणतिं स्फुरन्ते पर्यन्ते मदगरिम निष्पन्दमधुभप्रसक्तिं यत्रैते विदधति महानीलमणयः आर्य नमतां निचेन्द्रनीलप्रभवेन मुकुन्दपादुके भवती तमसा निरस्यति तमः कण्टकमिव कण्टकेनैव इति कवितार्किकसिंहस्य सर्वतन्त्रस्वतन्त्रस्य श्रीमद्वेङ्कटनाथस्य श्रीमद्वेदान्ताचार्यस्य कृतिषु श्रीरङ्गनाथपादुकासहस्रे इन्द्रनीलपद्धतिर्विंशी। ॐ